इदानीं द्वितीयं योगसूत्रं खलु। योगः चित्तवृत्तिनिरोधः इति। तस्य साधारण अर्थः ह्यः अस्माभिरवलोकितः। चित्तवृत्तीनां निरोधः, निरोधः नाम अत्र प्रलयः, लीनता, लयः, अनुत्पत्तिः इत्यर्थः। भाष्यमस्ति सर्वशब्द अग्रहणात् संप्रज्ञातोपि योगः इत्याख्यायते। योगः चित्तवृत्तिनिरोधः इत्युक्तम्। अत्र चित्तवृत्तीनां निरोधः योगः इति चेत् कासां वृत्तीनाम् इति न उक्तम्, अथवा कतीनाम् इत्यपि न उक्तम्। कतीनां चित्तवृत्तीनां निरोधः योगः इत्यपि अत्र सूत्रे न उक्तमस्ति। चित्तवृत्तीनां निरोधः एकस्याः, द्वयोः, तिसॄणां, चतस्रूणां, पञ्चानां निर्देशः कोऽपि नास्ति। तस्मात् सर्वचित्तवृत्तीनां निरोधे एव योगः इति सूत्रे उल्लेखः नास्ति। तथापि नास्ति। सर्वचित्तवृत्तीनां निरोधः योगः इत्यपि नास्ति सूत्रे। तेन ज्ञायते सर्वशब्द अग्रहणात् योगः सर्वचित्तवृत्तिनिरोधः इति न उक्तवान्। सर्वशब्द अग्रहणात् सूत्रे किं भवति? संप्रज्ञातोपि योगः इति आख्यायते। संप्रज्ञातसमाधिः इति ह्यः यदस्माभिः दृष्टमासीत् तत्र एका चित्तवृत्तिः तिष्ठति। ध्येये वस्तुनि चित्तं तिष्ठति इति कारणात् ध्येयवस्त्वाकारेण चित्तवृत्तिः तत्र अस्ति इति कारणात् एका वृत्तिरवशिष्यते। एका वृत्तिरवशिष्यते इति कारणात् सर्वासां चित्तवृत्तीनां लयः तत्र न जातः अस्ति। तथापि सः योगः इति वक्तुं शक्यते। यतोहि सूत्रे सर्व इति शब्दग्रहणं न कृतम्। सर्वशब्द अग्रहणात् संप्रज्ञात योगः इति आख्यायते। संप्रज्ञातोपि योगः इत्याख्यायते। इतः परं वदति चित्तं विप्रख्या प्रवृत्ति स्थितिशीलत्वात् त्रिगुणम्। इदानीं क्रमशः विवरणम् आरभते। चित्तं कीदृशं भवति इति चेत् चित्तं त्रिगुणं भवति, अर्थात् गुणत्रयात्मकं भवति। त्रयः गुणाः यस्य तत् त्रिगुणं चित्तं। त्रिगुणं चित्तं भवति। त्रिगुणं चित्तं भवति इत्यत्र चिह्नं किमप्यस्ति वा इति चेत् अस्ति। प्रख्या, प्रवृत्तिः, स्थितिः इति शीलत्रयं दृश्यते चित्ते। शीलं नाम अत्र स्वभावः इत्यर्थः। शीलत्रयम् अत्र दृश्यते। प्रख्या शब्दस्य अर्थः प्रतीतिः, बोधः, ज्ञानम्, अवगमः। प्रवृत्तिः नाम विषयेषु चित्तस्य इन्द्रियद्वारा प्रवृत्तिः। प्रवृत्तिः तन्निष्ठता, विषयनिष्ठता प्रवृत्तिः, व्यापारः। प्रवृत्तिशब्दस्य साधारणतः क्रिया इत्यर्थः अथवा व्यापारः इत्यपि अत्र अर्थः। अर्थात् चित्तस्य इन्द्रियप्रणालिकया विषयेषु व्यापारः प्रवृत्तिः। स्थितिशब्दस्य अर्थः स्तम्भः, स्तब्धता, स्तम्भीभावः। एवम् अत्र त्रीणि चिह्नानि दृश्यन्ते। प्रख्या नाम बोधः। सांख्यशास्त्रेपि ख्यातिः इति आगच्छति। ख्यातिः इति शब्दः अस्ति, ख्यातिशब्दः प्रयुज्यते। ख्यातिः नाम प्रतीतिः इत्यर्थः। ख्यातिः, प्रतीतिः। प्रख्या नाम प्रतीतिः इत्येव अर्थः।
प्रख्या प्रवृत्ति स्थितिशीलत्वात् त्रिगुणम सत्यम चित्तस्य प्रख्यापि संभवति प्रवृत्तिरपि संभवति स्थिति नाम स्तब्धता निद्रादिषु स्तब्धतापि भवति चित्तस्य तेन ज्ञायते यत् त्रयः गुणाः चित्ते कार्यं कुर्वन्तः सन्ति एतत् चित्तं त्रिगुणात्मकम् यतोहि प्रख्या इति यत् कार्यमस्ति तत् सत्त्वगुणस्य कार्यं प्रवृत्तिः व्यापारः यः अस्ति क्रिया क्रिया अस्ति रजोगुणस्य कार्यम् अपि च स्थितिः स्तब्धता स्तम्भीभावः यः अस्ति सः तमोगुणस्य कार्यम् अत एव तत्र उक्तमस्ति खलु तत्र सत्त्वं निर्मलत्वात् प्रकाशकमनामयम् प्रकाशकमस्ति तत् सत्त्वं सत्त्वगुणस्य तत् कार्यं सत्त्वगुणः सम्प्रति कार्यं कुर्वन् अस्ति इति कारणादेव अस्माकं बाह्यः बोधः अस्ति पुरस्तादेवमस्ति मार्गः अस्ति एवमस्ति सः अस्ति इत्यादि यथार्थबोधः यः जायमानः अस्ति अयं बोधः सत्त्वगुणस्य कार्यं सत्त्वगुणः यदि कार्यपरः नास्ति अथवा सम्यक् कार्यं कर्तुं न क्षमः तत्र अस्माकं सम्यक् बोधोऽपि न भवति संशयः इति सः उच्यते अपि च कार्यप्रवृत्तिः कार्यं कर्तव्यं मया इति या चिकीर्षा इति शब्देन अस्माभिः वक्तुं शक्यते कर्तुम् इच्छा इति सा कर्तुम् इच्छा रजोगुणस्य कार्यं रजो जुषे जन्मनि सत्त्ववृत्ते इति बाणभट्टस्य मङ्गलश्लोके कादम्बर्यां परमात्मा रजो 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 गुणोपाधिकः भूत्वा सृष्टिं करोति इति उच्यते तो तत्र एव प्रवृत्तिः आरभ्यते खलु सृष्टिर्नाम प्रवृत्तिः एव स्थितिः स्तब्धता तमोगुणस्य कार्यम् प्रमादालस्य निद्राभिः तन्निबध्नाति भारत इति उक्तवान् सर्वत्र एव स्तब्धता अस्ति जाड्यम् आलस्यम् इति यदुच्यते तत्रापि तन्द्रा निद्रा सर्वत्र एव चित्तम् एकत्र स्थितं न चलति एव तमोगुणादेव तद्भवति एवं गुणानां कार्यम् अत्र स्पष्टतया दृश्यते इति कारणात् चित्तं त्रिगुणात्मकम् इति सिद्ध्यति सांख्यशास्त्रदृष्ट्या अथवा योगशास्त्रदृष्ट्या अथवा अस्माकं गीतादिग्रन्थदृष्ट्या अपि समग्रं जगत् त्रिगुणात्मकं त्रिगुणात्मकं जगत् अपि गुणः गुणः इति व्यवह्रियते कारणभूतः गुणः कार्यात्मकश्च गुणः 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 इत्येव व्यवह्रियते सांख्यमते किम् अस्ति मूलप्रकृतेः परिणामः जगत् इति परिणामः नाम सः कः अर्थः इति चेत् प्राक्तनस्य एव द्रव्यस्य रूपान्तरं खलु तर्हि तत्रापि स एव गुणः अर्थात् कारणात्मना यः गुणः स एव कार्यात्मना अपि दृश्यते तस्मात् गुणः गीताग्रन्थस्य श्लोकः बहु सम्यक् अस्ति गुणाः गुणेषु वर्तन्ते इति गुणा गुणेषु वर्तन्ते इति मत्वा न सज्जते तत्र कारणं कार्यं द्वयमपि गुणः इत्येव व्यवह्रियते कार्यस्यापि गुणः इत्येव व्यवहारः सांख्यपरिभाषया भवति तस्मात् तत्र गुणत्रयस्य आलोचनं यदस्ति एतद् बहु सम्यक् अस्ति उपनिषत्सु केवलं श्वेताश्वतरोपनिषदि गुणानां प्रस्तावः दृश्यते गुणेशः इति शब्दः तत्र भवति गुणानां प्रस्तावः तत्र अस्ति अन्यत्र तथा गुणानां प्रस्तावः न दृश्यते अयं केवलं महाभारतादिग्रन्थे अथवा स्मृतिग्रन्थेषु लभ्यते तर्हि प्रख्यारूपं चित्तसत्त्वं रजस्तमोभ्यां संसृष्टम् ऐश्वर्यविषयप्रियं भवति प्रख्यारूपं हि चित्तसत्त्वम् अत्र योगशास्त्रे कस्य शब्दः प्रयुज्यते चित्तसत्त्वं बुद्धिसत्त्वम् इति द्वयोः अर्थयोः एक एव अर्थः सत्त्वप्रधाना बुद्धिः बुद्धिसत्त्वम् इत्युच्यते अथवा सत्त्वप्रधानं चित्तं चित्तसत्त्वम् इत्युच्यते अन्यत् तत्र नूतनः कोऽपि अर्थः नास्ति सत्त्वगुणात्मकं चित्तम् अथवा सत्त्वप्रधानं चित्तं चित्तसत्त्वम् चित्तसत्त्वं कीदृशम् इति चेत् रजस्तमोभ्यां संसृष्टं रजसा
तमसा च गुणेन संसृष्टम नाम संयुक्तम इत्यर्थः। संसृष्टम संयुक्तम, संसर्गः इति शब्दः प्रयुज्यते अस्माभिः। संसर्गः इति शब्दः संयोगार्थे एव प्रयुज्यते। अतः कृतप्रत्ययान्तमिदं रूपं संसृष्टमिति सम्बद्धं संयुक्तम् इत्यर्थः। रजोगुणेन तमोगुणेन च संसृष्टं संयुक्तं चित्तं कीदृशं भवति? ऐश्वर्य विषय प्रियं भवति। ऐश्वर्यं नाम ज्ञायते वा? ऐश्वर्यं नाम प्रभुत्वम् इत्यर्थः। प्रभुत्वम्, ईश्वरस्य भावः अथवा ईश्वरभावः ऐश्वर्यं खलु। ईश्वरभावः ऐश्वर्यम्, ईश्वरभावः कः? प्रभुत्वम् इत्यर्थः। रजोगुणस्य तमोगुणस्य च संपर्कः यदा सत्वगुणस्य जायते तदा तत् चित्तम् ऐश्वर्य विषय प्रियं भवति। अर्थात विषयः आवश्यकः मम कृते इति इच्छायुक्तं भवति तत्। ऐश्वर्यं नाम प्रभुत्वं। प्रभुत्वं नाम किम् इति चेत् राज्ञः स्थानम् अथवा प्रधानमन्त्री राष्ट्रपति प्रवृत्तिस्थानम् इति न अर्थः। ऐश्वर्यं नाम ईश्वरभावः नाम तथा न अर्थः अत्र। ईश्वरभावः नाम उदाहरणम् अवलोकयन्तु। वयं यत्किञ्चित् वस्तु पश्यामः, लेखनी पुस्तकम् इत्यादि यत्किञ्चित् वस्तु भवति तत् अवलोकयामः, तदस्माकं कार्योपयोगी अस्ति चेत् तत् मम अस्तु इति कृत्वा तस्य क्रयणं कुर्मः। यस्य वस्तुनः क्रयणं ग्रहणं वा वयं कुर्मः, मम कृते तदस्तु इति कृत्वा यत् ग्रहणं कुर्मः तत्र सम्बन्धः कीदृशः अस्ति इति आलोचयन्तु। एतत् वस्तु मम अस्ति इति चेत् एतस्य स्वामी अहं बुभूषुः, अतः तत् मम अस्तु इति अहम् इच्छामि। एवं खलु भवति। अस्य वस्तुनः स्वामी अहं, तर्हि अत्र ईश्वरत्वम् अहम् इच्छामि इत्यर्थः। तदा एव तत् मम वस्तु इति भवति। यावत्पर्यन्तं मत्स्वामित्वम् अत्र नास्ति तावत्पर्यन्तं तद्वस्तु मम भवितुं नार्हति। तर्हि अस्य स्वामी अहम् इति चेत् तद्वस्तु मम इत्यपि सिद्धं भवति। तदेव ऐश्वर्यम्। ऐश्वर्यम् इच्छामि नाम तद्वस्तु मदधीने तिष्ठतु इत्यर्थः। अर्थात् मदीयं भूत्वा तिष्ठतु इत्येव तात्पर्यम् अन्ततः। तर्हि पदार्थानाम् इच्छा भवति इत्यर्थः। प्रख्यारूपं हि चित्तसत्वम्, अर्थात् ज्ञानात्मकं सत्वप्रधानं यत् चित्तम् अन्तःकरणं बुद्धिः अस्ति तद्यदा रजोगुणेन तमोगुणेन च संसृष्टं भवति तदा लौकिक विषयेच्छुकं भवति इत्यर्थः। तदेव चित्तसत्वं तमसा अनुविद्धं। रजोगुणः अत्र नास्ति, तमोगुणः केवलं। तमसा अनुविद्धं चेत् चित्तसत्वं यदा तमसा अनुविद्धं नाम संयुक्तमित्येव अर्थः। अनुविद्धं संयुक्तं तव आक्रान्तम् इत्यपि अर्थः। अनुविद्धम् इति आक्रान्तम् इत्यपि अर्थे प्रयुज्यते। प्रसिद्धः श्लोकः अस्ति खलु, सरसिजम् अनुविद्धं शैवलेनापि रम्यम् इत्यत्र शैवलेन अनुविद्धं सरसिजम् इति खलु अन्वयः। शैवलेन अनुविद्धं तमसा अनुविद्धं चित्तसत्वं कीदृशं भवति इति चेत् अधर्म अज्ञान अवैराग्य अनैश्वर्योपगम भवति। उपगम भवति नाम तत् उपगच्छति, तदुपगच्छति नाम तद्युक्तं भवति इत्यर्थः। अधर्मः अज्ञानम् अवैराग्यम् अनैश्वर्यम् इति चत्वारः अर्थाः अत्र उक्ताः सन्ति। अधर्मः नाम धर्माद् बहिर्भूतम्, ज्ञानादन्यत् अज्ञानम्, अवैराग्यं नाम विषयलोलुपता, अनैश्वर्यं नाम वस्तुषु अप्रभुत्वम्, पदार्थेषु अप्रभुत्वम् अनैश्वर्यम्। एतत्
चतुष्टयं यदस्ति तत् चित्तसत्त्वं केवलं तमोगुणेन यदा आक्रान्तं भवति तदा भवति। तर्हि तमोगुणप्रधानं चित्तं यस्य भवति तस्य कार्यमिदानीं वर्णितवान्। तत्र केवलम् अज्ञानं तिष्ठति, सर्वमेव मिसअण्डर्स्टाण्डिङ्ग्, यत्किञ्चित् आलोचना, यत्किञ्चित् जीवनपद्धतिः एवं लोके दृश्यते खलु। विलक्षणचिन्तनम्, अण्डर्स्टाण्डिङ्ग् एव भिन्नं, तत्सर्वम् एवं भवति, अज्ञानमेव तत्। अपि च अधर्मः, अधर्मः सम्यगेव दृश्यते तदा। वञ्चनकार्यम् अथवा मारणं, मर्डर् इत्यादि कार्यं, मिथ्याभाषणम् इत्यादिकं सर्वं सम्यगेव दृश्यते। तत् जीवनसाधकम् इति सः मन्यते। मम जीवनसाधनम् एतदस्ति इति सः मन्यते। अधर्मः, अवैराग्यं, विषयलोलुपता। जीवनं नाम किम् अस्ति इति चेत् केवलम् एन्जाय्मेण्ट्। तत् मद्यपानेन, बीडीपानेन यत्किञ्चित् सर्वं क्रियते। तेपि तादृशाः सन्ति। मद्यपायी यः अस्ति सः तस्य अन्यस्मिन् मद्यपायिनि महती करुणा भवति, एतदपि दृश्यते। एवं बीडीपानादिषु अपि एवमेव दृश्यते। कश्चित् जनः प्रातरारभ्य बीडी न प्राप्तवान् इति चिन्तयतु। सायङ्काले कश्चित् दृष्टवान्, मुखं दृष्ट्वा यत् ज्ञायते तत् आश्चर्यमस्ति। कश्चित् बीडीपानकर्ता अन्यं दृष्ट्वा जानाति यत् अयं बीडीपानं करोति, वक्तव्यं नास्ति। ततः परं किं भवति, ये प्रातरारभ्य बीडी न प्राप्तं, एकं बीडी ददातु अस्ति चेत्, एवं वा, अरे प्रातरारभ्य न प्राप्तवान् इति एकं ददाति, अन्यथा आवश्यकं वा इति पुनः पृच्छति। तथा कृपा अपि भवति। ईदृशम् अज्ञानं कथं कथं कार्यं करोति। अज्ञानं नाम केवलं तद् ज्ञानशून्यता इति नास्ति। अज्ञानमपि यत्किञ्चिदाकारकं ज्ञानमेव। एवं खलु भवति। अज्ञानं नाम यत्किञ्चिदाकारकं ज्ञानं तत्, किन्तु तत् अस्मदभीष्टसाधकं नास्ति इति कृत्वा हेयम् इत्युपपादितमस्ति। अज्ञानमपि ज्ञानमेव। अत एव तत्र नञ् इत्यस्य अन्यत्वे प्रयोगः। ज्ञानभिन्नं यत्किञ्चित् ज्ञानम्, अर्थात् शुद्धज्ञानभिन्नं यत्किञ्चित् ज्ञानं तदज्ञानम्। अतः किं भवति, तमसा अनुविद्धं चित्तम् ईदृशं सर्वं कार्यं प्रवर्तयति। अनैश्वर्यं नाम कः अर्थः? अनैश्वर्यं नाम वस्तुषु इच्छा भवति किन्तु वस्तु लाभो न भवति, अपि च वस्तु संरक्षितुमपि सः न पारयति। धनम् आगच्छति किन्तु अन्यत् किमपि यत्किञ्चित् कार्यं कृत्वा निष्फलं कार्यं कृत्वा धनं नाशयति। अर्थात् तस्य प्रभुत्वं तत्र न तिष्ठति, वस्तु संरक्षणं न भवति। अनेके एवं लोके दृश्यन्ते। कुटुम्बे पूर्वकाले सम्यक् श्रीमन्तः, किन्तु अस्य काले सर्वं नष्टं जातं, गृहमपि इदानीं नास्ति, भिक्षुकवत् इदानीं तिष्ठति इत्येवं लोके मध्ये मध्ये दृश्यते। तेन किमस्ति, सः प्रभुः नास्ति। अर्थात् पदार्थानां क्षेमं न जानाति। योगक्षेमयोः सामर्थ्यमस्य नास्ति। सामर्थ्यनाशस्य मूलं किं? चित्तसत्त्वं केवलं तमोगुणेन आक्रान्तमस्ति, तेन तत्कार्यमेव दृष्टं भवति। अनैश्वर्यं नाम तथा अप्रभुत्वं। तत् अप्रभुत्वं भवति चेत् वस्तुलाभो न जायते, इच्छा तु तिष्ठति। इच्छाभङ्गः, आशाभङ्गः पुनः पुनः आत्मानं पीडयति। एतत् दुःखात्मकं जीवनं भवति तदा। तदेव नाम तदेव चित्तसत्त्वं तमसा अनुविद्धम् अधर्म अज्ञान अवैराग्यम्। अवैराग्यं नाम विषयलोलुपता। इच्छा भवति, प्रभुत्वं न भवति। विषयेच्छया साकं यदि ऐश्वर्यमपि तिष्ठति, ईश्वरभावोऽपि तिष्ठति, तर्हि किञ्चित् इच्छापूरणं भवति, काचित् तृप्तिरनुभूयते।
इच्छापूर्णं नाम कः अर्थः शास्त्रदृष्ट्या इति चेत् व्रणः जायते चेदत्र व्रणः जायते चेत् कण्डूतिर्भवति। कण्डूतिर्भवति चेत् नखेन वा अङ्गुल्या वा एवम् एकवारं कण्डूयनं क्रियते चेत् यथा भवति तथा। तदेव इच्छायाः पूरणम्। आशापूर्णं नाम तावानेव अर्थः शास्त्रे। एवं कण्डूयनं क्रियते चेत् एकवारं सम्यक् अनुभूयते। व्रणस्य उत्पाटनं नास्ति एतत्, व्रणस्य निर्मूलनं नास्ति एतत्। अत एव श्रीकृष्णेन उक्तं सुखं दुःखम् इत्येतत् द्वयमपि सोढव्यम् इति। प्रभावितः न स्यात्, सुखं दुःखं द्वयमपि सोढ्वा तिष्ठेत्। वयं किं कुर्मः, सुखं नाम अनुभवितुं योग्यम् इत्येव भावं गृहीत्वा तिष्ठामः। सुखं नाम तत् अनुभवितुं योग्यं, दुःखं तु निवारणीयम्। किन्तु शास्त्रदृष्टिः सुखमपि निवारणीयं प्रकृतेः कार्यत्वात्। स्वरूपलाभं प्रति तदपि प्रतिबन्धकम्। इतः परं किं कथयति इति चेत् तदेव प्रक्षीणमोहावरणं सर्वतः प्रद्योतमानम् अनुविद्धं रजोमात्रया धर्मज्ञानवैराग्य ऐश्वर्योपगं भवति। प्रक्षीणमोहावरणं चित्तसत्त्वं प्रख्यारूपं चित्तसत्त्वं तात ज्ञानप्रधानं चित्तं यदस्ति बुद्धिः चित्तसत्त्वं बुद्धिसत्त्वं यदस्ति तदेव यदि प्रक्षीणमोहावरणं भवति, मोहरूप आवरणं यस्य क्षीणमस्ति तत् प्रक्षीणमोहावरणं, क्षीणं मोहावरणं यस्य तत् प्रक्षीणं मोहावरणं। मोहः नाम अत्र अज्ञानमेव अर्थः। अतएव तत् किम् अस्ति, सर्वतः प्रद्योतमानं, सर्वदिशा तत् प्रकाशमानं। प्रकाशमानं नाम किं, सर्वत्र एतदित्थम् एतदित्थम् इत्थमिति निश्चयज्ञानयुक्तम् इत्यर्थः। सर्वतः प्रकाशमानं तदा तद्भवति चित्तं, प्रद्योतमानं प्रकाशमानम् अनुविद्धं रजोमात्रया। रजोमात्रया अनुविद्धं, रजोगुणलेशेन संयुक्तं, रजोगुणलेशेन संयुक्तं रजोमात्रया अनुविद्धं तच्चित्तसत्त्वं कीदृशं भवति, धर्म ज्ञान वैराग्य ऐश्वर्य उपगम भवति। धर्मोपगम भवति अर्थात् धर्मम् उपगच्छति इति धर्मोपगम। उपगच्छन्ति नाम तत् प्राप्नोति इत्यर्थः, अर्थात् तद्युक्तं भवति। ऐश्वर्यम् उपगच्छति इति ऐश्वर्योपगम। धर्म ज्ञान वैराग्य ऐश्वर्योपगम भवति तदा। अर्थात् त्रयः गुणाः ये सन्ति, येषु त्रिषु गुणेषु तत्र सत्त्वम् इति यदस्ति, सत्त्वम् इति सत्त्वगुणः अयं ज्ञानप्रधानः, निर्मलत्वात् अयं प्रकाशकः इति श्रीकृष्णः अपि उक्तवान्। प्रकाशकः नाम सः ज्ञानप्रधानः। प्रकाश नाम एवं लैट् नास्ति, प्रकाशः नाम अत्र ज्ञानम् इत्यर्थः। प्रकाशस्य ज्ञानस्य च स्वभावः समानः इति कृत्वा ज्ञान इति शब्दप्रयोगस्थले प्रकाशः इत्यपि प्रयुज्यते। तमसो मा ज्योतिर्गमय इत्यादिषु तथैव, तयोः कार्यं समानं। प्रकाशस्य कार्यं किम् अस्ति इति चेत् वस्तुनः यथावत् प्रदर्शनं प्रकाशस्य कार्यमस्ति, ज्ञानमपि तथा। तमसः कार्यं किम् अस्ति, यथार्थस्य आच्छादनम् अथवा अन्यथा प्रकाशनं, तत् तमसः कार्यम्। अन्धकारे कदाचित् किं भवति, कदाचित् सः स्थाणुः अपि पुरुषवत् दृष्टो भवति, शिलापि किञ्चित् दूरस्था शिलापि भूतवत् दृश्यते, बालवृक्षः अपि भूतवत् कदाचित् दृष्टः भवति। अर्थात् अन्धकारः पदार्थम् अन्यथा प्रथयति, कदाचित् आच्छादयति। गर्तः अस्ति इत्येव न दृश्यते, किन्तु गर्ते पतितो भवति अन्धकारे। तमसः तत्कार्यम्। अज्ञाने सत्यपि इत्थमेव भवति, वस्तुस्थितिः आच्छादिता भवति अथवा अन्यथा प्रदर्शिता भवति, तदपि अज्ञानकार्यम्। तस्मात्
प्रकाशः नाम ज्ञानं बोधः सत्वगुणः यः अस्ति अयं ज्ञानप्रधानः अर्थात् ज्ञानकार्यं यद्यदस्ति तत्सर्वं सत्वगुणस्य कार्यं सत्वगुणं यदा सव्यापारं भवति अर्थात् एक्टिव् इति यदुच्यते अस्माभिः आङ्ग्लभाषया यदा एतद् एक्टिव् भवति तदा ज्ञानकार्यमेव मुख्यतया भवति युष्माभिरनुभूयते अत्र वर्गे कदाचित् दिने निद्रा महती भवति वर्गे कदाचित् नैव भवति तमोगुणः यदा आधिक्येन डोमिनेट् करोति चित्ते तदा आलस्यं निद्रा जाड्यम् इत्यादि सर्वं भवति अद्य मम वर्गे श्रोतुम् इच्छा एव नास्ति इति आलोचयन्ति सत्त्वगुणः यदा सम्यक् भवति तदा श्रोतुं महान् उत्साहो भवति तत् ज्ञानकार्यात्मकः सः गुणः ज्ञानकार्यसाधकः गुणः तस्य अत्र रजः तमः इति यौ द्वौ गुणौ स्तः एतयोः सम्पर्कः सर्वदा अस्ति अर्थात् गुणत्रयमेलनं सर्वदा अस्ति किन्तु कस्यचित् गुणस्य आधिक्यं कयोश्चित् गुणस्य न्यूनता इति सर्वदा भवति सत्त्वगुणस्य आधिक्ये ज्ञानं सुखं समाधानं सान्त्वनं सन्तृप्तिः धर्मः इत्यादिकं भवति रजोगुणस्य प्राबल्ये कार्यतत्परता भवति व्यापारः अथवा विषयेच्छुकता जगति तदावश्यकं तत् कर्तव्यं तन्न कृतम् इदानीं करणीयम् इत्यादिकं यद्वयम् आलोचयामः सर्वमेतत् सत्वं तमश्च आक्रम्य रजोगुणः एव मुख्यतया तिष्ठति सव्यापारो जायते तदा तादृशं कार्यं भवति तमोगुणः एव यदा प्रधानो भवति तदा अस्य कार्यं प्रमाद आलस्य निद्राभिस्तन्निबध्नाति भारत रजो रागात्मकं विद्धि तृष्णासङ्गसमुद्भवम् एवम् उक्तवान् खलु तृष्णासङ्गसमुद्भवम् तत्तत् कार्यं भवति अस्माभिः योगसाधनेन मुख्यतया प्रथमस्तरे किं सम्पादनीयमस्ति सत्त्वगुणस्य शुद्धिः सत्त्वगुणस्य शुद्धिः सम्पादनीया अस्ति सत्त्वशुद्धिः इति शब्दप्रयोगः क्रियते खलु भाष्यादिग्रन्थे युष्माभिः दृष्टः स्यात् तादृशशब्दः सत्त्वशुद्धिः चित्तस्य शुद्धये कर्म न तु वस्तूपलब्धये चित्तशुद्धिः देव आत्मशुद्धिः इत्यपि प्रयुज्यते योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वा आत्मशुद्धये आत्मशुद्धिरेव चित्तशुद्धि आत्मना शुद्धिर्नाम चैतन्यस्वरूपिणः आत्मना शुद्धिः नास्ति सः स्वयमेव शुद्धः नित्यशुद्धबुद्धमुक्तस्वभावः शुद्धीकरणमस्य नास्ति शुद्धीकरणं चित्तस्य अस्ति आत्मशब्दः चित्तार्थे प्रयुज्यते शास्त्रे तस्मात् चित्तं नाम न चित्तशुद्धिर्नाम सत्त्वशुद्धिः सत्त्वगुणस्य शुद्धिः सत्त्वगुणस्य शुद्धिः कथं भवति रजोगुणस्य तमोगुणस्य च निवारणेन भवति रजोगुणस्य कार्यं तमोगुणस्य कार्यं यावत् न्यूनं स्वल्पं भवति तथा तथा सत्त्वगुणः शुद्धः भवति गुणत्रययोगः अस्ति खलु गीताग्रन्थे तत्र भाष्यकारः स्पष्टतया वर्णयति एतत् गुणत्रयं विभज्य वर्णयति भगवान् तत्र कारणं किम् इति चेत् रजोगुणकार्याणि तमोगुणकार्याणि च त्यक्त्वा परिहृत्य त्यक्त्वा सत्त्वगुणस्य कार्यम् एव सेवनीयम् अनुष्ठातव्यम् इति बोधयितुं विभज्य वर्णयति इति कथयति तस्मात् गुणत्रयमाश्रित्य एव सर्वं तत्र वर्णयति खलु सात्विकं दानं राजसिकं दानं तामसिकं दानम् इत्यादि सर्वं गुणत्रयमाश्रित्य एव विभज्य वर्णयति सत्त्वस्य शुद्धिः सम्पादनीया तेन चित्तसत्त्वम् इति यदुच्यते बुद्धिसत्त्वम् अथवा शास्त्रे उक्त चित्तशुद्धिरूपं यत् कार्यमस्ति शास्त्रोक्तं तत् सिद्ध्यति रजोगुणस्य मात्रा नाम लेशः
सत्त्वगुणः अस्ति चेत् एतत् कार्यपरं न भवति, अस्य क्रियासामर्थ्यं नास्ति। तत् एक्शन् इति यदस्ति तत् एक्शन् रजोगुणस्य कार्यं। सत्त्वगुणः पङ्गुवत्, रजोगुणः अन्धवत्। अन्धः गन्तुं पारयति, पङ्गुः द्रष्टुं पारयति। तयोर्मेलनं जायते चेत् प्रक्रिया तु भवति। यत् स्थानं गन्तव्यं तावत्पर्यन्तं गन्तुमर्हति। तस्मादत्र किम् अस्ति, रजो मात्रा इति शब्दः प्रयुक्तः। रजो लेशः नाम सत्त्वगुणः प्रधानः स्यात्, तस्य अधीने रजोगुणः स्यात्, तदा किं भवति, एतेन गुणेन क्रियमाणम् एतत् कार्यं तत् सत्त्वप्रभावितं भवति। सत्त्वगुणप्रभावितं भवति नाम धर्मकार्यं भवति, ज्ञानकार्यं भवति, वैराग्यस्य कार्यं भवति, उत्तमं कार्यं तदा एव भवति। यदा रजोगुणः एव सत्त्वमाक्रम्य तिष्ठति तदा किं भवति, अन्यथा कार्याणि तु भवन्ति किन्तु अन्यथा कार्याणि भवन्ति। तमसा चेत्तु विलक्षणानि एव कार्याणि भवन्ति। तस्मात् सत्त्वगुणस्य अंडर तिष्ठेत् रजोगुणः। रजोमात्रया अनुविद्धं चित्तसत्त्वं किं करोति इति चेत् तत् धर्मज्ञान वैराग्य ऐश्वर्योपगम भवति। वैराग्यं नाम परमहं वर्णयिष्यामि। वैराग्यं नाम अस्माकं विवेकशक्तेः परिपक्वावस्थायाः फलं वैराग्यं। विवेकशक्ति यदा अत्यन्तं परिपक्वा भवति तदा वैराग्यं स्वयमेव जायते। विषयात् निवृत्तिः, विषयेषु अनिच्छुकता, अनाकृष्टस्य विषयैः विद्यानां पारदृश्वनः इति उक्तवान् खलु कालिदासः। विषयैरनाकृष्टत्वं तस्य परिपाकस्य लक्षणं तत्। आकृष्टो भवति चेत् सः बालिशः खलु। बालानां पुरस्तात् कन्दुकम् उपस्थापयामश्चेत् बालकः शीघ्रम् आकृष्टो भवति। युष्माकं पुरस्तात् कन्दुकम् इति स्थापयता कन्दुकं भवतु इति वदन्ति। अत्र कारणं किम् अस्ति, कन्दुके इच्छायाः अभावः भवताम् अस्ति। यदि बालवत् वयमपि आकृष्टाः स्याम तर्हि लोकः किं मन्यते, एते बालिशबुद्धयः इति लोकः मन्यते। पश्यतु, अत्र वयं कन्दुके वैराग्यम् इच्छामः, प्रशंसामः। सर्वमेव वस्तु इत्थम् अस्माकं परिपाकबलात् त्यक्तं भवेत्। यथा कन्दुकं बाल्यकाले अस्माकम् आकर्षकमासीत्, सम्प्रति नास्ति। तद्वत् कदाचित् काले इदं जगदेव नावश्यकम् इति परिपाकः आवश्यकः अस्ति अस्माकं। जगत् आवश्यकम् इत्येव मृत्युपर्यन्तं तिष्ठति चेत् सः बालः भूत्वा एव मृतः इत्यर्थः। लोके एवं दृश्यते खलु, वार्धक्यकाले परिणयः क्रियते अनेकैः, तर्हि अत्यन्तं बालिशः अस्ति। बालाः पण्डितमानिनः, एतत् श्रीरामः वर्णितवान् वाल्मीकिरामायणे। बालाः पण्डितमानिनः अयोध्याकाण्डे राजधर्मोपदेशं कुर्वन् भरतं प्रति बालाः पण्डितमानिनः, पण्डितमानिनः ये सन्ति ते सर्वे बालाः। विषयैः आकृष्टो भवति नाम बालिशबुद्धिः। विषयः सः कन्दुकं भवतु, कार्यानं भवतु, आकृष्टो भवति तर्हि बालिशः। तस्मात् वैराग्यमिति यदस्ति तस्य नाम परिपाकः एव सः। तस्मात् वैराग्यं शास्त्रे प्रशस्यते। तदेव रजोलेशमलापेतं स्वरूपप्रतिष्ठं सत्त्वपुरुष अन्यताख्यातिमात्रं धर्ममेकध्यानोपगं भवति। तदेव चित्तं यदस्ति तत् चित्तं
रजोलेशमलापेतम् रजोगुणस्य मात्रया अपि अनपेतम् असंयुक्तम् अर्थात केवलं सत्वमात्रं शुद्धं सत्वं यदा भवति तदा किं भवति तत् स्वरूप प्रतिष्ठं भवति चित्तं यदस्ति तत् चित्तं तादृशं चित्तसत्वं स्वस्वरूपे प्रतिष्ठितं भवति स्वरूपे प्रतिष्ठितं भवति चेत् किं भवति सत्वपुरुष अन्यता ख्याति सत्वपुरुष अन्यता ख्याति मात्रं तद्भवति सत्वं नाम तत्रत्यं चित्तं पुरुषः नाम आत्मा जीवः तयोः अन्यता अन्यता नाम भेदः अत्र महाप्राणथाकारः नास्ति सत्वपुरुष अन्यथा ज्ञानम् इति नास्ति अन्यता ज्ञानम अन्यता नाम अन्यत्वं भेदः अर्थात प्रकृतेः कार्यं यदस्ति तत् महत्तत्वतः आरभ्यते खलु महत्तत्वं बुद्धिः ततः परम् अहङ्कारः मनः अहङ्कारादेव पुनः इन्द्रियाणि विषयाः आगच्छन्ति भूतानि ततः आगच्छन्ति तर्हि सर्वमेव एतद् यदस्ति एतत् सर्वमेव प्रकृतिः गीताग्रन्थे क्षेत्रक्षेत्रज्ञयोगे अस्ति खलु महाभूतान्यहङ्कारो बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकञ्च पञ्चचेन्द्रियगोचराः इच्छा द्वेषसुखं दुःखं सङ्घातश्चेतना धृतिः इति क्षेत्रं समासेन सविकारमुदाहृतम् एतत् क्षेत्रम् इत्युक्तवान् सर्वमेव एतत् क्षेत्रमस्ति अस्माकं मनः मनसि जायमानः भावनाश्च सर्वमेतत् प्रकृतिः अहं नास्मि तर्हि अहम् अन्यः प्रकृतिः अन्या इत्याकारकज्ञानमेव सत्वपुरुष अन्यता ख्यातिः सत्वपुरुष अन्यता ख्याति ख्यातिर्नाम प्रतीतिः सत्वपुरुष अन्यता ख्यातिः अहम् अन्यः शरीरमन्यत् बुद्धि बुद्धेरनुभवः इंद्रियाणि इंद्रियाणाम् अनुभवः शरीरम् अस्य अनुभवः सर्वमेतत् प्रकृतिः अहं ततः अन्यः इत्याकारक बोधः प्रकृति पुरुष अन्यता ख्यातिः सः बोधः जीवने प्राप्तव्यः अस्ति सः बोधः कदा जायते इति चेत् सत्वगुणमेव शुद्धतया यदा तिष्ठति तदा जायते अन्यगुणाभ्याम् आक्रान्तं सत्वं यदा भवति तदा तु तन्न भवति तर्हि शुद्धिरावश्यकी शुद्ध्यर्थमेव कर्मयोगः वर्णितः अस्ति खलु भगवता कर्मयोगस्य वर्णना शुद्ध्यर्थमेव उक्तः अस्ति आरुरुक्षोर्मुनेर्योगं कर्मकारणम् उच्यते तर्हि तादृशं चित्तं कीदृशं भवति धर्ममेघध्यानोपगं भवति धर्ममेघध्यानम् इति अस्मिन् योगशास्त्रे वर्ण्यते अग्रे वर्णयिष्यते धर्ममेघः धर्ममेव मेहति इति वर्षति इति धर्ममेघः अर्थात् तत्र किं भवति समाध्यवस्थायां स्वस्य आनन्दं स्वयम् अनुभवति सः समाधिः धर्ममेघसमाधिः इत्युच्यते अथवा धर्ममेघध्यानम् इत्यपि उच्यते अस्यैव पादे अन्ते तस्य विवरणम् अस्ति पठिष्यामः अग्रे वयं धर्ममेघध्यानम् इति धर्ममेघध्यानोपगं भवति तदेव चित्तम् अर्थात् आत्मानन्दं प्राप्तुं तद् योग्यं भवति स्वस्मिन् आनन्दः कः अस्ति इति किञ्चित् सैम्पल् अनुभवति तदा चित्तं यदा स्वस्मिन् किञ्चित् सैम्पल् अनुभवति तदा बाह्येषु वस्तुषु तस्य इच्छा न भवति तत् कृष्णेन उक्तं खलु ये हि संस्पर्शजा भोगाः दुःखयो नयेवते आद्यन्तवन्तः कौन्तेय न तेषु रमते बुधः एकवारम् अवगत गच्छति चेत् पुनः सः तत्र न रमते न तेषु रमते बुधः तदर्थं पूर्वम् अन्तरनुभवः आवश्यकः
धर्ममेघ मेघ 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 ध्याने किं भवति स्वस्मिन् कीदृशी तृप्तिरस्ति इति किञ्चित् सैम्पल् अनुभूतिर्भवति। अनुभूतिः प्रत्याख्यातुं न शक्यते। तत्परं प्रसंख्यानम् इत्याचक्षते ध्यायेन। पश्यतु, सत्त्वपुरुष अन्यताख्यातिरूपं यत् धर्ममेघ ध्यानम् इत्युच्यते, प्रकृतिः अन्य पुरुषः अन्यः इत्याकारक बोधे एव तिष्ठति चेत् स्वतृप्तिरनुभूयते। तत् परम प्रसंख्यानम् अत्युत्कृष्टं परमोच्चं ध्यानं वा ज्ञानं वा उच्यते। प्रसंख्यान शब्दस्य अर्थः ध्यानं, विचारः अथवा बोधः, ज्ञानम् इति अनेके अर्थाः। तदेव सांख्यशास्त्रम् इत्युच्यते खलु। प्रसंख्यानं, प्रसंख्यानं नाम आलोचनम् इत्यपि अर्थः। अत्युत्कृष्टम् आलोचनम्, आलोचनं च तद् ज्ञानात्मकमेव। अर्थात् बुद्ध्या साधयितुं योग्येषु ज्ञानेषु परमं ज्ञानं नाम सत्त्वपुरुष अन्यताख्यातिः। ततः परं बुद्धिसाध्यं कार्यं नास्ति। ततः परं बुद्धिः एस्केप भवेत्। बुद्धिः यदा एस्केप भवति तदा पुरुषः स्वस्वरूपम् अनुभवति। यावत्पर्यन्तं बुद्धिः एस्केप न भवति तावत्पर्यन्तं पुरुषः स्वस्वरूपं न अनुभवति। अतः बुद्धेः लयः, चित्तवृत्तीनां निरोधः सम्पादनीयः। तत् परम प्रसंख्यानम् इति आचक्षते ध्यायिनः। ध्यायिनः नाम अत्र योगाभ्यासशीला योगिनः, ध्यानशीलाः। चितिशक्तिरपरिणामिनी अप्रतिसंक्रमा दर्शित विषया शुद्धा च अनंता च। चितिशक्तिः अपरिणामिनी। चितिशक्तिः इति शब्दः अत्र योगशास्त्रे प्रयुज्यते। चितिशक्तिः इति शब्दस्य अर्थः आत्मा, चेतनः, चैतन्यरूपी इत्यर्थः। चितिः चित्, चित् नाम चैतन्यम् इत्युच्यते खलु। चिदानंद, सत्, चित्त, आनंद इत्यादि शब्देषु वयम् अवलोकयामः। चित् तदेव चितिः इत्यपि उच्यते। चितिः इति शब्दः स्त्रीलिङ्गे, तिन् प्रत्ययान्तः शब्दः स्त्रीलिङ्गे भवति चितिः। चितिशक्तिः नाम चैतन्यम् अथवा आत्मा इत्यर्थः। चितिशक्तिः कीदृशी? अपरिणामिनी, परिणामरहिता। चितिशक्तेः अन्यत् यद्यदस्ति प्रकृतिः अथवा तत्कार्यभूतम् अन्यद् यद्यदस्ति तत्सर्वं परिणामशीलं। पुरुषः परिणामशीलः नास्ति। परिणामशीलः नाम परिवर्तनशीलः नास्ति सः। चितिशक्तिः अपरिणामिनी अप्रतिसंक्रमा। अप्रतिसंक्रमा नाम गतिरहिता। प्रतिसंक्रमो नाम गतिः, गतिरहिता। गतिर्नास्ति। अचलोऽयं सनातनः इति कृष्णः उक्तवान् खलु। अच्छेद्योऽयमदाह्योऽयम् अक्लेद्यो शोष्य एव च नित्यः सर्वगतः स्थाणुः अचलोऽयं सनातनः। न चलति आत्मा। अप्रतिसंक्रमा चितिशक्तिः। अपि च सा दर्शित विषया शुद्धा च अनन्ता च। एतत् ज्ञातव्यमस्ति। दर्शित विषया इति शब्दः प्रयुक्तः। तद् एवं भवति, पुरुषः यः अस्ति तस्य ज्ञानसाधनत्वेन बुद्धिर्भवति। बुधज्ञाने इति धातोः करणे क्तिन् क्रियते चेत् बुद्धिः इति शब्दः बुध्यते यया। पुरुषः यया विषयान् बुध्यते सा बुद्धिः। अतएव अस्य अपरं नामधेयम् अंतःकरणम्। अंतःकरणं नाम तत् इंटर्नल इन्स्ट्रुमेंट अस्ति। तत् आन्तरिकं साधनम् अस्माकं। हस्तादिकं बहिः यदस्ति एतत् बहिष्करणम् अस्ति। एतत् बाह्ये स्थितं करणम्। एतत् बुद्धिः अथवा मनः अन्तः स्थितं करणं। करणं नाम साधनं। तदेव अंतःकरणम् इति शब्दस्य अर्थः अयम्। तर्हि करणं कस्य इति चेत् पुरुषस्यैव करणम्। अयं पुरुषः चितिशक्तिः, पुरुषस्य करणं बुद्धिः।
एषा बुद्धिः। बुद्धेः पंच इंद्रियाणि सन्ति, पंच ज्ञानेन्द्रियाणि सन्ति। एतानि सूक्ष्माणि सन्ति इति कारणात् सूक्ष्माणां लोके अवस्थानार्थम् एव अधिष्ठान रूपेण अथवा आश्रयात्मना स्थूल शरीरं प्रदत्तं पंचभौतिकं। सर्वमेव एतत् प्रकृतेः कार्यम्। एतत् बुद्धितः आरभ्य सर्वमेतत् प्रकृतेः कार्यम्। अत्र किं भवति, पुरस्तात् घटो विद्यते इति चेत् घटस्य ग्रहणं चक्षुरिन्द्रियेण क्रियते। चक्षुरिन्द्रियद्वारा बुद्धौ घटः अवगतो भवति। बुद्धिः तत् ज्ञानसाधनं। बुद्धौ घटस्य प्रतीतिर्भवति। एवं शब्दस्य प्रतीतिः कर्णेन्द्रियेण बुद्धौ भवति। सर्वेषाम् इन्द्रियाणाम् एवमेव स्वस्व अर्थस्य ग्रहणं भवति। ग्रहणस्य अन्ते फलं बुद्धौ भवति। बुद्धौ यदा तस्य ज्ञानं भवति तदा बुद्धिरवगम्यते, एतद् मया ज्ञायते इति। इदानीम् अत्र किं भवति, इदानीम् एषा बुद्धिः यत् जानाति तत्सर्वं पुरुषः अहं जानामि इति अभिमानकारणात् मन्यते। अभिमानम् अहङ्कारः, अभिमानः अहङ्कारः, अभिमानोऽहङ्कारः इत्यस्ति खलु तत्र युष्माकं ग्रन्थे वेदान्तसारे। अभिमानः अहङ्कारः। अहङ्कारः नाम सः कः अर्थः, यत् मम वस्तुतः नास्ति तत् मम मम इति बोधम् उत्पादयति। मद्यपानादिवत्। मद्यपानानन्तरं दृश्यते तत् सर्वं मम साम्राज्यं, तत्र कः आगच्छति, श्वः प्रातः किमपि नास्ति, नार्मल्। मदः यावत्पर्यन्तं तिष्ठति तदा एवं भवति। एवम् अहङ्कारः इति प्रकृतेः प्रोडक्ट् भवति। यथा बुद्धिः, मनः, इन्द्रियं, पञ्चभूतानि प्रकृतेः प्रोडक्ट् अस्ति, तद्वत् अहङ्कारः इति कश्चित् विलक्षणः उन्मादकः अंशः सः प्रकृतेः प्रोडक्ट् अस्ति। तस्य सम्बन्धात् किं भवति, बुद्धेः कार्यं यदस्ति तत्सर्वं मम इति मिथ्याबोधः अथवा अन्यथाबोधः पुरुषस्य भवति। तदा किं भवति, घटमहं जानामि इति अयं मन्यते। सुखदुःखाद्यनुभवोऽपि इत्थमेव। अनुभवस्य अन्तिमभूमिः वस्तुतः बुद्धिः। अभिमानकारणात् पुरुषः तत् मम इति मन्यते। अहङ्कार विमूढात्मा कर्ता अहमिति मन्यते। एवमत्र वस्तुस्थितिः। तस्मात् विषयं दर्शयति बुद्धिः पुरुषं प्रति। तस्मात् चितिशक्तिः पुरुषः कः, दर्शितः विषयः यं प्रति सः दर्शित विषयः। बुद्ध्या विषयः दर्शितो भवति यं प्रति सः दर्शित विषयः। अत्र स्त्रीलिङ्गे अस्ति चितिशक्ति इति कारणात्, तस्मात् दर्शित विषया इति स्त्रीलिङ्गे निर्देशः कृतः। अर्थात् पुरुषस्य लोके यत्किञ्चित् अवगमनार्थं स्वीयं सामर्थ्यं नास्ति। किमर्थम्, अयं यः पुरुषः अस्ति, अयं पुरुषः अज्ञानग्रस्तः अस्ति इति कारणात् स्वकीयं यत् सर्वज्ञत्वमस्ति तत् नानुभवति। अज्ञान आच्छादकारणात्। अज्ञानेन आवृतं ज्ञानं तेन मुह्यन्ति जन्तवः। सर्वज्ञत्वादि सामर्थ्यं नष्टम् इति स्वयम् अनुभवन् किं करोति, यत्किञ्चित् ज्ञानार्थं बुद्ध्या प्रदर्शितं ज्ञानमेव श्रेष्ठम् इति मत्वा प्रवर्तते जगति। स्वयमेव अन्धः किं करोति, अन्यस्मिन् जने विश्वसिति। तस्मात् बुद्ध्या यत् प्रदर्श्यते तत्सर्वं श्रेष्ठमेव ज्ञानम् इति मन्यते पुरुषः।
वस्तुतः बुद्धिः एतत् स्थानं त्यक्त्वा यदा एस्केप् भवति तदा अयं स्वस्वरूपम् अनुभवति। जपापुष्पस्य निष्कासने जाते सति स्फटिकमणि यथा स्वस्वरूपम् अनुभवति। तस्मात् अस्याः बुद्धेः लयार्थमेव अयं योगः शासितः अस्ति अनुष्ठातुम्। तद् बुद्धेर्लयः स्यात्। एषा चितिशक्तिः दर्शितविषया अपि च अनन्ता च। सर्वे आत्मानः विभवः इत्युच्यन्ते खलु। विभवः इत्युक्ते साङ्ख्यशास्त्रे अपि तथैव। आत्मा यः अस्ति सः विभुः। विभुः नाम सर्वव्यापकः। तथैव अनन्ता। सत्त्वगुणात्मिका च इयम् अतो विपरीता विवेकख्यातिः इति। विवेकख्यातिः नाम प्रकृतिपुरुष अन्यथा प्रतीतिः। अन्यथा प्रतीतिर्नाम भेदबोधः। प्रकृतिरन्या पुरुषः अहमन्यः। शरीरमन्यत् पुरुषः अहमन्यः इति बोधः। सा अतः विपरीता नाम विरुद्धा भिन्ना। प्रकृतिपुरुष अन्यता ज्ञानं चितिशक्तितः भिन्नमेव खलु। अतः तस्यामपि विरक्तं चित्तं तामपि ख्यातिं निरुणद्धि। पश्यन्तु, प्रकृतिपुरुष अन्यता ज्ञान प्राप्त्यनन्तरं तत् ज्ञाने एव सः तृप्तो न भवेत्। मया इदानीं गृहीतं प्रकृतिः अन्या अस्ति, अहम् अन्यः अस्मि इत्येवं बुद्ध्वा तूष्णीं न तिष्ठेत् तावता एव तेन न सन्तोष्टव्यं। पुनः साधनानुष्ठानं कर्तव्यं। प्रकृतिपुरुष अन्यता बोधे अपि विरक्तो भवेत्। तत्रापि आसक्तो न स्यात्। अतः तस्यामपि विरक्तं चित्तं प्रकृतिपुरुष अन्यता ख्यातौ अपि अनासक्तं चित्तं तामपि ख्यातिं निरुणद्धि। तामपि प्रतीतिं निरोधयति। सम्यक् उक्तवान्। प्रकृतिपुरुष अन्यता ज्ञानमपि नावश्यकं। यतोहि प्रकृतिपुरुष अन्यता ज्ञानमपि बुद्धिवृत्त्यात्मकमेव अस्ति। बुद्धिवृत्त्यात्मकं यत् ज्ञानं तत्सर्वं पारमार्थिकम् अथवा परमोच्चं न भवति। तत् परमसाध्यं नास्ति, साधनभूतं मध्ये। तदवस्थं चित्तं संस्कारोपगं भवति। एतत् सर्वं परम् आगच्छति वस्तुतः। तदवस्थं चित्तम् अर्थात् तस्याम् अवस्थायां स्थितं यत् चित्तमस्ति तत् संस्कारमात्रोपगं भवति। अर्थात् प्रकृतिपुरुष अन्यता ज्ञानेन स्थितं यत् चित्तमस्ति तत्र चित्तं संस्कारयुक्तं भवति, किन्तु संस्कारः तत्र कार्यपरः न भवति, कार्यं न करोति। एतत् परम् आगच्छति वस्तुतः। अस्मिन्नेव ग्रन्थे वयं पठिष्यामः अन्तिमभागे। संस्काराणां तदनन्तरं निर्बीजीकरणमपि भवति। सः निर्बीजसमाधिः। पश्यतु, निर्बीजसमाधिः। संस्कारयुक्तं चित्तं तत्र तिष्ठति, किन्तु तत्र संस्कारः स्वीयं कार्यं न करोति। इदानीम् अस्माकं यत् चित्तमस्ति अस्मिन् चित्ते संस्कारः स्वीयं कार्यं कुर्वन्नेव अस्ति। तस्मादेव चित्तमेतत् चञ्चलं भवति। चञ्चलं भवति नाम कार्यपरमस्ति, विक्षिप्तमस्ति। किन्तु तत्र संस्कारः कार्योत्पत्तिसामर्थ्यं न प्राप्नोति। कार्योत्पत्तिः अस्य नष्टा भवति, कार्योत्पत्तिक्षमता नष्टा भवति। तदा अंकुरोत्पत्तिनाशहीनं बीजं यथा भवति तथा अंकुरोत्पत्तिसामर्थ्यशून्यं बीजं सदपि व्यर्थं यथा तद्वत् प्रकृतिपुरुष अन्यताज्ञानप्राप्त्यनन्तरं संस्कारः सन्नपि स्वीयं कार्यं साधयितुं न पारयति। अर्थात् चित्तं लोके जगति संसारे वा विक्षेपयितुं न पारयति। निर्बीजसमाधिः तत्र सिद्ध्यति। निर्बीजसमाधिरपि अतीव उन्नतः अस्ति, विलक्षणः अस्ति। अस्य प्रतिपादनमपि अस्मिन्नेव पादे अन्ते वयं पठिष्यामः। तत्रैव विवरणं सम्यक्। निर्बीजसमाधिर्नाम कः इति इदानीं वर्णन नैव कर्तव्या। वस्तुतः क्रियते चेत् सर्वं कन्फ्यूषन् एव भवति। न तत्र किञ्चित् सम्प्रज्ञायते इत्यसम्प्रज्ञातः। निर्बीजसमाधौ किमपि न ज्ञायते।
स्वभिन्नं किमपि न ज्ञायते इति कारणादेव असंप्रज्ञातः समाधि न किमपि संप्रज्ञायते न तत्र किंचित् संप्रज्ञायते इत्यसंप्रज्ञातः तस्मात् द्विविधः सः योगः चित्तवृत्तिनिरोधः योगः द्विविधः इति अन्ततः वक्तव्यं भवति। प्रथमः योगः संप्रज्ञातसमाधिः इति योगः एकाग्रम् इति चित्तभूमेः नामान्तरम् एकाग्रम् इति यत् चित्तभूमिः आसीत् तस्याः नामधेयं संप्रज्ञातसमाधिः। निरुद्धमिति अन्तिमा या भूमिका अस्ति तत् असंप्रज्ञातसमाधिः। तस्मात् द्विविधः सः योगः असंप्रज्ञातसमाधिः संप्रज्ञातसमाधिः इति। संप्रज्ञातसमाधिः पूर्वं साध्यते तत् साधन परिपाकबलात् असंप्रज्ञातसमाधिः साध्यते। तस्मात् द्विविधः योगः चित्तवृत्तिनिरोधः चित्तवृत्तीनां निरोधः यः अस्ति स एव योगः इत्युच्यते स च द्विविधः मन्तव्यः। वस्तुतः पंचसु भूमिषु अपि चित्तवृत्तीनां किंचित् किंचित् स्थैर्यं निरोधः जायते किन्तु प्राक्तनं यत् भूमित्रयमस्ति तत् योगपक्षे नास्ति। यतोहि तत् स्वस्वरूपलाभं प्रति साहाय्यं न आचरति तत् केवलं सांसारिकम् अतः तद् योगपक्षे नास्ति। योगपक्षे अस्ति एकाग्रमिति भूमिकायां स्थितः संप्रज्ञातयोगः संप्रज्ञातसमाधिः निरुद्धमिति भूमिकायां स्थितः असंप्रज्ञातसमाधिः। असंप्रज्ञातसमाध्यवस्थायां चित्तस्य एकापि वृत्तिर्न भवति। अत्र एका वृत्तिः तिष्ठति अत्र एकापि वृत्तिर्नास्ति चित्तं जीरो भवति। जीरो चित्तं जीरो भवेत्। एवं द्विविधः योगः इत्युक्तवान्। पश्यामः परम्।